ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಜಗದುತ್ಪತ್ತಿಕರ್ತ್ರೇ ಚ ಸ್ಥಿತಿಸಂಹಾರ ಹೇತವೇ ಭವಪಾಶ ವಿಮುಕ್ತಾಯ ದತ್ತಾತ್ರೇಯ ನಮೋಸ್ತುತೆ. एतस्य श्लोकस्य पदविच्छेदः एवं भवेत्. जगत् उत्पत्तिकर्त्रे, जगदुत्पत्तिकर्त्रे इति समस्तं पदं सन्धिविच्छेदः जगत् उत्पत्तिकर्त्रे इति. च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमः अस्तु ते. एतस्य अन्वयः अत्र विद्यते. जानीमः. जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय ते नमः अस्तु. अत्र अत्रिमुनेः सुतः दत्तात्रेयः देवः पूज्यः यः अस्ति तं वयं नमामः, तं वयं प्रार्थयामहे. सः दत्तात्रेयः जगदुत्पत्तिकर्ता अस्ति. एतस्य जगतः उत्पत्तिं सः निर्वहति. अतः सः त्रिमूर्तिस्वरूपः. त्रिमूर्तिषु ब्रह्मणः कार्यं सृष्टिकार्यं यदस्ति तस्य अंशरूपेण अत्र अयं विचारः प्रकटीकृतः. जगदुत्पत्तिकर्ता इति तस्मै नमः. जगदुत्पत्तिकर्त्रे चतुर्थी विभक्तिः. पुनश्च स्थितिसंहारहेतवे, सः स्थितिमपि पश्यति, संहारकार्यस्य लयकार्यस्यापि अंशरूपेण वर्तते दत्तात्रेयः. यथा सृष्टिस्थितिलयानां त्रयाणां कार्याणाम् अधिपतयः भवन्ति ब्रह्म विष्णुमहेश्वराः, तेषाम् अंशरूपेण दत्तात्रेयः विद्यते. अतः सः उत्पत्तिकर्ता स्थितिसंहारहेतुः च वर्तते. अपि च भवपाशविमुक्तः अस्ति सः. भव नाम संसार, संसारपाशात् विमुक्तः अस्ति. अपि च अस्मान्नपि भवपाशात् संसारपाशात् सः विमोचयति. तादृशाय दत्तात्रेयाय नमो नमः. हे दत्तात्रेय, संबोधना प्रथमा अस्ति. हे दत्तात्रेय ते नमः अस्तु, तुभ्यं प्रणामः इति अत्र संस्कृतार्थः विद्यते. अयं श्लोकः अनुष्टुप् छन्दसि वर्तते. एकवारं गायाम. जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोस्तुते. अन्यमेकं श्लोकं स्वीकृत्य आगमिष्यामि. तावत्पर्यन्तम् एतस्य श्लोकस्य अभ्यासं कुर्वन्तु. शुभमस्तु. धन्यवादः.